ओम नमो नमः ओम नमो भगवते वेदांताय श्रीमद्वेदान्तवादविशिष्टमहात्म्ने आं क्रों भगवते स्वाहा श्रीमताभ्यो नमो नमः घोरेश्वर स्वामी देवताभ्यो नमो नमः श्री देवताभ्यो नमो नमः ओम हिरण्यवर्णां हरिणीं सुवर्णरचितस्रजां चन्द्रां हिरण्यं लक्ष्मीं जातवेदो ममावह कामआवह जातवेदो लक्ष्मीमन्तकामिनीं यस्यां हिरण्यं ध्येयं रामस्वं पुरुषानहम् अश्वपूर्वारदमच्चामस्तिनादप्रबोधिनीं श्रियं देवीमुपास्महे श्रीर्मादेवी दुषितां कामसोऽस्मितां हिरण्यप्राकारमाख्यां ज्वलन्तीं गुप्तां तर्पयन्तीं पद्मे सदा पद्मवदनां तां नोपवहे श्रीं श्रीर्मेघटितो लक्ष्मीर्मेः नश्यत् मनसः कामनाकोटिं च वासचित्तं श्रीमतीं वसुनागुं रूपमं यस्यामहे श्रीतानसं तद्धूय प्रतिभूतिमयि सम्भवद्वं श्रीर्माशेर्नित्ये मातरं पद्ममां इन्द्रां हिरण्यं लक्ष्मीं जातवेदो ममः काम आवह जातवेदो लक्ष्मीमन्तकामिनीं यस्यां हिरण्यं विन्देयं रामस्वं पुरुषाणं अश्वपूर्वागतिमुख्यमस्तिनादप्रबोधम् हे लक्ष्मी च प्रसन्नं पराङ्कुशौभाषमवेदनिद्रां करवहन्तीं करुणास्नस्तां भानात्मकुटुकरुवान्तीं